नक्षत्राणि रूपम् अस्मिनो व्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्मः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो वस्तु विपदे शंसचतुष्पदे ओम शांति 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 ओम सहस्रशीर्षं देवं विश्वासं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतत्परमाणि नित्यं विश्वं नारायणं हरिं विश्ववेदं पुरुषसत्त्वेष्वपजीवति विश्वस्यात्मेश्वरं शाश्वतं शिवमक्षितं नारायणं महामेरुं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ज्ञानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिष्टतत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्द्रं विश्वशम्भुवम् पद्मकोशप्रतीकाशुकं हृदयं चाप्यतोमुखम् अधोनिश्यामयस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् तन्त्रदैवं शिलाभिस्थूलं पद्याकोशसन्निभं तस्यास्ते सुचिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महागन्धिर्विश्वाचिर्विश्वतोमुखः सोऽग्रभुग्निवरतिष्ठन्नाहारमचरत्कविः यज्ञपूर्वमनश्यायेश्वयस्तस्य सन्ततः वन्दापयति स्वं देहमापादितनमस्तकः तस्य मध्ये वह्निशिखा नियोर्वाविवस्थितः नीलवो यदमध्यस्थः विद्युल्लेखे भास्वरः नीवारशुद्धवत्तग्निः गीताभासत्यनुपमा तस्याः शिखायाः मध्ये परमात्मा व्यवस्थितः स ब्रह्म सचिवः हरिसेन्द्रशोधरः परमस्वराट् सत्यं परं ब्रह्मपुरुषं विश्वमेन्द्रं पूर्वरेतं विरूपाक्षविश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः सोमनाति यतो निदः निवेदः सनः परिषदति दुर्गाणि विश्वानावेद सिन्धुर्विदात्यग्निः तामग्निवर्णां तरसा ज्वलन्तीमैरोचनीं कर्मफलेषु पृष्टाः दुर्गां देवीं चरणमां प्रपद्ये सुरसितरसे नमः कर्मे त्वं पालयान्यो अस्मान् वसुविदधि दुर्गाणि विश्वाः पूषपृथ्वी बहुलानपूर्वीभवातोकायतनयाय शय्योः विश्वाणि नो दुर्गः जातवेदस्सिन्धुर्ननावागुविदातिपर्षि अग्ने अत्रिवन्मनसा गणानो अस्माकं बोधिगजातनूनाः यदनाचिजगं सामानमुग्रमग्निगं भूयर्वहासरसात् सनः परिषदि दुर्गाणि विश्वाक्षामध्ये बोधिनि दुर्गात्यग्निः तत्तोषिकमीड्यो अद्वैष्णाक्षो नानव्यशसत्सि स्वाञ्चाग्ने तनुमं विप्रय स्वासंयत्यसौ भगमाय जस्व गोविदुष्टमयितो निशिक्तं तवेनेन्द्रविष्णुरणसञ्जलेम नागस्य पृष्ठमपि संवसानमवैष्णवीं लोके पालयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतसरितां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावजातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विद्येयं कामश्वं पुरुषाणहम् अश्वपूर्वामृतमध्यामस्तिनादरोहिणीं श्रियं देवीमुपह्वये श्रीर्वादेवीर्जुषतां कांसोऽस्तिनां हिरण्यप्राकारां भाद्रां ज्वलन्तीं धृतां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं देवीर्देवष्टाम्बुधारां तां पद्मिनीं चरणमां प्रपद्ये लक्ष्मीं मे नश्यतां त्वां प्रणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽतिबिल्वः तस्य फलान्यन्ताभिनन्दकुमायान्तरायाक्षवाक्या लक्ष्मीः उपैतुमां देव सकलीर्विश्वमननासः प्रादुर्भूतोऽस्ति राज्ये सिद्धिर्विदधातु मे कृतिपासामलां ये रामलक्ष्मीर्नाशयाम्यहं भूमिमसविर्दृश्य सर्वाणि हृदये ग्रहात् ग्रन्थद्वारा
ईश्वरीकुं सर्वभूतानां कामिमोपक्वयेष्यम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां भूमन्नस्य महेश्वरः कर्दमेन प्रजा भूतामहि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्मवाहिनीम् आपस्सदन्तु स्निग्धानि नीतमसमे गृहे निच देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं चन्द्राभिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यकरणीं यष्टिमतामेतमानीं सूर्याभिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावरजातवेदो लक्ष्मीं नभगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विद्येयं पुरुषाणम् महादेवे च विद्महे विश्वलक्ष्मी च धीमहि तन्नो लक्ष्मी प्रचोदयात् देवी विश्वाची भद्रा सुमनस्यमाना त्वया दृष्टान्तमाना दुर्गा ब्रह्मदेव विदते सुधीराः त्वया दृष्टश्चित्रवतिः त्वया ब्रह्मात्मश्रीबुधत्वया त्वया दृष्टश्चित्रं विन्दते वसुसानो जुषस्वत्रविनो नमेते मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उमापादतामुष्टरस्सुता अप्सरास्या मेधा गन्धर्वेषु च यमनः दैवी मेधा सरस्वती सा माहा मेधा सुरभिर्विश्वतां स्वाहा आमा मेधा सुरभिर्विश्वरूपायनिवन्नाटकनीजगम्या पूज्यस्वती पयसा बिम्लमाना सा माहा मेधा सुप्रतीकाजुषन्ता मयि मेधा मयि प्रजा मयि हृदिस्तेजो ददातु मयि मेधा मयि प्रजा मयि इन्द्रियं ददातु मयि मेधा मयि प्रजा मयि सूर्यो राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्।